नरसिंहपदं वरमन्त्रमिदं भयविघ्नहरं भवभावहरं तव नाम वदामि सदा मनसा शरणागतमेव विलोकय। भुवि नारपदेन हि जीवगणं प्रथितं हृदि संस्थितसिंहमिति स्फुरितं तव रूपमहो मधुरं मम जीवपदं हर सत्कृपया। रजनीचरनाशक देवगुरु रजनीकरतुल्यस्मितानन हृद्रजमाशु विनाशय शुद्धतनु भजनीय गुणान्वित भद्रनिधे। नृहरे मम हृत्कुहरे विहराद्भुत चिल्लहरीयुत तत्त्वनिधे शुभ सान्ध्य स्वरूप वरेण्य विभो तव भर्गमहं प्रणमामि मुदा। दशरूपधर प्रणताप्त हरे दश दिक् परिपूर्ण महप्रसृते दशनोद्भवदुग्ररुचि प्रचुर प्रशमं कुरु दुःख भयानिह मे। दितिजाहित दिव्यनखायुधते वितताकृतिरेव मदीय हृदि त्वरितं विशतु भ्रममाशु हरत्वरिमर्दन मर्दय मे दुरितम्। कमला परिदीप्त निजाङ्क नमः कमलाक्ष मदीय मनः कमले कमनीयतरं तव दिव्यतनु कमलोज्ज्वलनाभमहङ्कलये। वरभागवतस्तुतपादयुगं मम मानसमन्दिरदीप्तिकरं वरणीय गुणान्वित विश्वगुरु स्मरणीय चरित्र नतोऽस्मि सदा। महाक्षीरवाराशि मध्यस्थितं ताम्रसच्छेषसिंहासनस्थं मुरारिं सदा द्रष्टुमिच्छामि श्रीनारसिंहं विना त्वां गतिर्नास्ति विष्णु प्रसीद। न जानामि योगं न च ध्याननिष्ठा न चोपासनादिक्रियाजालदीक्षा न मन्त्रादिसिद्धिर्न च ध्यानबुद्धिः परं त्वत्पदाब्जे प्रपन्नोऽस्मि विष्णु। वज्रनखं तीक्ष्णदंष्ट्रं स्तम्भमध्ये विराजितम् कृपावीररसोपेतं श्रीनृसिंहमहं भजे श्रीनृसिंहमहं भजे।